जय गुरुजी। अथ श्री शिव महापुराणे सप्तम्या वायवीय संहिता उत्तर भाग। अथ पंचविंशोऽध्यायः। उपमन्यु उवाच अनुक्तं चात्र पूजाया क्रमलोपभयादिव यत्तदन्य प्रवक्ष्यामि समासान्न तु विस्तरात्। हविर्निवेदनात् पूर्वं दीपदानादनन्तरं कुर्यादावरणाभ्यर्चा प्राप्ते नीराजनेऽथवा तत्रेशानादिसधान्तं रुद्रादस्त्रान्तमेव च शिवस्य वा शिवायाश्च प्रथमावरणे जपेत्। ईशान्यां पूर्वभागे च दक्षिणे चोत्तरे तथा पश्चिमे च तथाग्नेया मैशान्यां नैऋते तथा वायव्यां पुनरैशान्यां चतुर्दिक्षु ततः परं गर्भावरणमाख्यातं मन्त्रसम्पातमेव वा हृदयादस्त्रपर्यन्तमथवापि समर्चयेत्। तद्वहि पूर्वतः शक्रं यमं दक्षिणतो यजेत्। वरुणं वारुणे भागे धनदं चोत्तरे बुध ईशमैषे नलं स्वीये नैऋत्ये नैऋतिं जयेत्। मारुते मारुतं विष्णु नैऋते वीधिमैश्वरे बहिः पद्मस्य वज्राद्धान्यब्जान्तान्यायुधान्यपि प्रसिद्धरूपाण्याशासु लोकेशानां क्रमाद्रजेत्। देवं देवीं च सम्प्रेक्ष्य सर्वावरणदेवता बद्ध्याञ्जलिपुटा ध्येया समासीना यथा सुखं। सर्वावरणदेवानां स्वाभिधा नैर्नमोयुते पुष्पैः सम्पूजनं कुर्यान् नत्वा सर्वान् यथाक्रमं। गर्भावरणमेवापि यजेत् स्वावरणेन वा योगे ध्याने जपे होमे बाह्ये वाभ्यन्तरेऽपि वा। हविष्वषड्विधं देयं शुद्धं मुद्रान्नमेव च पायसं दधिसम्मिश्रं गौडं च मधुना प्लुतम्। एतेष्वेकमनेकं वा नानाव्यञ्जनसंयुतं गुडखण्डान्वितं दध्यान् मथितं दधिचोत्तमं। भक्ष्याण्यपुपमुख्यानि स्वादुमन्ति फलानि च रक्तचन्दनपुष्पाढ्यं पानीयं चातिशीतलं। मृदु एलारसाक्तं न खण्डं पूगफलस्य च दलानि नागवल्ल्याश्च युक्तानि खदिरादिभिः गौराणि स्वर्णवर्णानि विहितानि शिवानि च शैलमेव सितं चूर्णं नातिरुक्षं न दूषितं। कर्पूरं चाथ कङ्कोलं जात्यादि च नवं शुभम्। आलेपनं चन्दनं स्यान्मूलकाष्ठं रजोमयं। कस्तूरिका कुङ्कुमं च रसो मृगमदात्मक। पुष्पाणि सुरभिण्येव पवित्राणि शुभानि च निर्गन्धान्युर्गन्धानि दूषितान्यूषितानि च स्वयमेव विशीर्णानि न देवानि शिवार्चने। वासांसि च मृदून्येव तपनीयमयानि च विद्युर्दलयकल्पानि भूषणानि विशेषतः। सर्वाणि एतानि कर्पूरनिर्यासा गुरुचन्दने आदुपितानि पुष्पोद्यैर्वासितानि समन्तत। चन्दना गुरुकर्पूर कुष्ठगुङ्गुलुचूर्णकै धृतेन मधुना चैव सिद्ध्योधूपप्रशस्यते। कपिला सम्भवेनेव धृतेनातिसुगन्धिना नित्यं प्रदीपिता दीपः शस्ता कर्पूरसंयुता। पञ्चगव्यं च मधुरं पयोदधिधृतं तथा
कपिलासम्भवं शम्भोरिष्ठं स्नाने च पानके आसनानि च भद्राणि गजदन्तमयानि च सुवर्णरत्नयुक्तानि चित्राण्यस्तरणानि च मृदुपदानयुक्तानि सूक्ष्मतूलमयानि च उच्चावानि रम्याणि शयनानि सुखानि च नद्यः समुद्रगामिन्यो नदाद्वाम्ब समाह्यतं शीतश्च वस्त्रपूतं तदिशिष्टं स्नानपानयो छत्रं शशीनिभं चारु मुक्तादाम विराजितं नवरत्नचितं दिव्यं हेमदण्डमनोहरं चामरेण सिते सूक्ष्मे चामीकरपरिष्कृते राजहंसद्वयाकारे रत्नदण्डोपशोभिते दर्पणं चापि सुस्निग्धं दिव्यगन्धानुलेपनं समन्ताद्रन्तरत्नसशस्त्रं स्रग्वरैश्वापि भूषितं गम्भीरनिनदशङ्खो हंसकुन्देन्दुसन्निभ आस्य पृष्ठादिदेशेषु रत्नचामीरकार्चित काहलानि च रम्याणि नानानादकराणि च सुवर्णनिर्मितान्येव मौक्तिकालङ्कृतानि च भेरीमृदङ्गमुरजति मच्छपटहादय समुद्रकल्पसन्नाद्या कल्पनीया प्रयत्नत भाण्डान्यपि च रम्याणि पात्राण्यपि च कृत्स्नश तदाधाराणि सर्वाणि सौवर्णान्येव साध्यते आलयं च महेशस्य शिवस्य परमात्मन राजावसथवत्कल्प्यं शिल्पशास्त्रोक्तलक्षणम् उच्चप्रकारसम्मिन्नं भूधराकारगोपुरम् अनेकरत्नसञ्छन्नं हेमद्वारकपाटकं तत्पजाम्बूनदमयं रत्नस्तम्भशतावृतं मुक्ताधामवितानाढ्यं विद्रुमद्वारतोरणं चामीकरमयै मुकुटे कुम्भलक्षणे अलङ्कृतशिरोभागं स्त्रराज्येन चिहितम् राजन्यार्हनिवासैश्च राजविद्यादिशोभिते प्रोश्रितप्रांशुशिखरैः प्रासादैश्च समन्तत आस्थानस्थानवैर्येष्व स्थितैर्दिक्षु विदिषु च अत्यन्तालङ्कृतप्रान्तम् अन्तरावरणैरिव उत्तमस्त्रीसहस्रैश्च नृत्यगेयविशारदे वेणुवीणाविदग्धैश्च पुरुषैर्बहुर्भिर्युतं रक्षितं रक्षिभिर्विगजवाजिरथान्विते अनेकपुष्पवाटिभिर्नेकैश्च सरोवरै दीर्घकाभिरनेकाभिर्दिग्विदिक्षु विराजितं वेदवेदान्ततत्त्वज्ञे शिवशास्त्रपरायणे शिवाश्रमतैर्भक्ते शिवशास्त्रोक्तलक्षणे शान्ते स्मितमुखे स्फीते सदाचारपरायणे शैवैर्माहेश्वरैश्चैव श्रीमद्विसि सेवितं द्विजे एवमन्तर्बहिर्वार्थ यथाशक्तिविनिर्मिते स्थाने शिवामये दान्ते दारवे ज्येष्ठकामये केवलं मृण्मये वापि पुण्यारण्येऽथवा गिरो नाद्यां देवालयेऽन्यत्र देशे वाथ गृहे शुभे आढ्यो वाथ दरिद्रो वा स्वकां शक्तिमवज्जयन् द्रव्यैर्यार्जितैरेव भक्त्या देवं समर्चयेत्
अथान्यायार्जितेष्वापि भक्त्या मर्चयेत् न तस्य प्रत्यवायोऽस्ति भाववश्यो ततः प्रभु न्यायार्जितैरपि द्रव्यैर्भक्त्या पूजयेद्यति न तत्फलमवाप्नोति भक्तिरेवात्र कारणं भक्त्या वित्तानुसारेण शिवमुद्दिश्य यत्कृतम् अल्पे महति वा तुल्यं फलमाड्य दरिद्र्यो भक्त्या प्रचोदितः कुर्यात् अल्पवित्तोऽपि मानव महाविभवसारोऽपि न कुर्याद्वतिकर्वित सर्वस्वमपि यो दद्यात् शिवे भक्तिविवर्जित न तेन फलभाक्ष्य स्याद्वक्तिरेवात्र कारणं न ततपोभिरत्युग्रेणं च सर्वैर्महामखे गच्छे शिवपुरं दिव्यं मुक्त्वा भक्तिं शिवात्मिकां गुह्यादग्युहतरं कृष्ण सर्वत्र परमेश्वरे शिवे भक्तिर्न सन्देहस्तया भक्त्यो विमुच्यते शिवमन्त्रजपो ध्यानं होमो यज्ञस्पश्रुतं दानमश्यनयं सर्वे भावार्थं नात्र संशय भावहीनो नर सर्वं कृत्वापि न विमुच्यते भावयुक्त पुनः सर्वं कृत्वापि मुच्यते चान्द्रायणसहस्रेश्च प्राजापत्यशतैस्तथा मासोपवासेष्वान्ये शिवभक्त्यस्य किं पुनः अभक्ता मानवाश्चास्मिर्लोके गिरिगुहासु च तपन्ति चाल्पभोगार्थं भक्तो भवेन मुच्यते सात्विकं मुक्तिदं कर्म सत्त्वे वे योगिनः स्थिता राजसं सिद्धिदं कुर्यु कर्मिणो राजसावृता असुरा राक्षसाश्चैव तमोगुणसमन्विता ऐहिकार्थं यजन्तीशं नराश्वान्येऽपि तादृशा तामसं राजसं वापि सात्विकं भवमेव च आश्रित्य भक्त्या पूजाद्यं कुर्वं भद्रसमश्नुते यतः पापार्णवात्रा तु भक्तिर्निरैव निर्मिता तस्मादत्युपपन्नस्य रजसा तमसा च किम् अन्त्यजो वादमो वापि मूर्खो वा पतितोऽपि वा शिवं प्रपन्नश्वेत्कृष्ण पूज्य सर्वसुरासुरे तस्मात् सर्वप्रयत्नेन भक्त्यैव शिवमर्चयेत् अभक्तानां कचिदपि फलं नास्ति यतस्ततः वक्ष्याम्यतिरहस्यं ते शृणु कृष्ण वचो मम वेदे शास्त्रे विद्विर्विचार्यं शुचिनिश्चितम् इति श्रीशिवमहापुराणे सप्तम्या वायवीयसंहितायाम् उत्तरभागे शिवशास्त्रोक्तपूजनवर्णनं नाम 25. जय गुरुजी।